सहस्रपात् स भूमिगुं सर्वविद्वादलिनसाङ्कुलं पुरुष एवेद एकं सर्वजभूतं च भाव्यामुदामृतसानो ददनीनातिरोहति एतावान् च महिमा तु जायात् स पुरुषः पादोऽस्य भवत् पुनः ततो विखुङ्व्याक्रामशासनान् शनि हे पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदेत पुरुषः पादोऽस्य भवत् पुनः ततो विखुङ्व्याक्रामशासनान् शनि अभि ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यरिचत्पश्चात् भूमिमतो पुरः तस्मात् स्यात् सर्वभूतः समृतं बृहदाज्यं पशुस्ताचक्रे वाप्यानारण्याग्राम्याचजे तस्मात् स्यात् सर्वभूतः ऋचसामानिजिरे छन्दागुंसिजिरे तस्मात् जायत तस्मात् स्वा अजायन्त जे केशो भया ततः गावो हजजिरे तस्मात् जात अजावयः तं दजं प्रेक्षेण प्रोक्षेण पुरुषं समग्रतः तेन देवा अजयन्त साध्यारिकाश्चे जद पुरुषन् वददा गतिदा वैकल्पयन् मुखं किमस्यासीत् किं बाहु किमरूपाता उच्यते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्य वस्य भद्रं शूद्रो अजायत चन्द्रमा मनसो च तक्षोः सूर्यो अजायत श्रोत्राद्वायु च प्राण च मुखादग्निरजायत नाभ्या आसीत् अन्तरिक्षगुं शिष्णोदौ समवर्तत पथ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् कल्पयन् श्री च दत्पुरुषेण हविका देवा चक्षुमुदा वसन्तोषासीदाग श्रीदयगृहैतम सर्धविः सप्तशासन् परिधस्त्र सप्तसमिधः कृता देवा दक्षन्तनवाना अवधं परुखं पशुं मदजेन जजमयतन्त देवास्तानि धर्माणि प्रथमान्या सन्नः तेहनाकं महिमानः सजन्त्रजत्र पूर्वे साध्याः सन्ति देवाः अन्व्यः समृत पृथिवीरसा स विश्वकर्मणः समोर्तदाग्रे तचेत्विष्टा विदते दूर्मेति तन् नर्तस्य देवत्मादानमग्रे वेदाहमेतं भर्गं महन्तमादित्यवर्णतमसा परस्तात् तमेव विदित्वा तिमितुमेति नान्यपन्था विदेति नाय प्रजापतिरतिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपास्यन्ति धीरा तस्मिन्नस्तु भुवनानि विश्वा जो देवेभ्यः आतपति जो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुद्राय ब्रह्मणे रुचं ब्रह्म जनयन्तु देवा अग्रेत पूर्वान् दद वै ब्राह्मणो विद्यात् स देवा असन्वसे श्रीश्चते लक्ष्मी च बहुरात्रि पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तं मयि सन्निखाण ॐ मयि खाण सर्वलोकं मयि खाण हरिः ॐ।